स्वाहा तं वाङ्मयस्तं चिन्मयः तमानन्दमयस्तं ब्रह्ममयः तं सच्चिदानन्दाद्वितीयसि तं प्रत्यक्षं ब्रह्मासि तं ज्ञानमयो विज्ञानमयोऽसि स्वाहा। सर्वं जगदनुन्मत्तो जायते सर्वं जगदनुन्मत्तस्तिष्ठति सर्वं जगदनुन्तरलयमिष्यति सर्वं जगदनुन्तरप्रत्येति तं भूमिरापानलानिलोनभः तं चित्तानुरात्पदानि स्वाहा। तं गुणत्रयातीतः तम् अवस्थात्रयातीतः तं देहत्रयातीतः तं कालत्रयातीतः तं मयाधारस्थितोऽसि नित्यं तं शक्तित्रयात्मकः तां योगिनोऽध्यायन्ति नित्यं तं ब्रह्मा तं विष्णुस्तं रुद्रस्तमिन्द्रस्तमग्निस्तं वायुस्तं सूर्यस्तं ब्रह्मभूर्भुवस्सु वरं स्वाहा। गणादिं पूर्वमुच्चार्य वर्णादिं तदनन्तरम् अनुस्वारपरवरः अर्थेन्दुलसजं पादेन वृद्धम् एतत्तवमनुस्वरूपम् लकारपूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारश्चाङ्गरूपम् बिन्दवत्तररूपम् नादस्सन्धानम् संविदा हिन्दिः सैषा गणेशविद्या गणकऋषिः विचर्गायत्री छन्दः गणपतिर्देवता। ॐ गं गणपतये नमः स्वाहा। एकदन्ताय स्वाहा। स्वाहा। स्वाहा।